नमस्कार। संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठों में आपने कर्तरी कर्मणि प्रयोगों के विषय में जानकारी प्राप्त की। इस पाठ में उसी विषय के बारे में और अभ्यास करेंगे। नमस्कारः। नमस्कारः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। पूर्वतन पाठे वयं कर्मणि प्रयोग विषये बहून् विषयान् ज्ञातवन्तः। यदि कर्मणि वाक्ये कर्मपदम् एकवचनान्तम् अस्ति तर्हि क्रियापदमपि एकवचनान्तं भवति। यदि कर्मपदं द्विवचनान्तम् अस्ति तर्हि क्रियापदं द्विवचनान्तं भवति। यदि कर्मपदं बहुवचनान्तम् अस्ति तर्हि क्रियापदमपि बहुवचनान्तं भवति। यथा गोविन्दः चित्रं लिखति, गोविन्देन चित्रं लिख्यते। गोविन्दः चित्रे लिखति, गोविन्देन चित्रे लिख्येते। गोविन्दः चित्राणि लिखति, गोविन्देन चित्राणि लिख्यन्ते। एतादृशं वयं जानीमः। इदानीम् अहं कर्तरि वाक्यानि वदामि। तत्र कर्मपदम् एकवचनान्तं भवति, तस्य कर्मणि वाक्यरीत्या परिवर्त्य भवन्तः वदन्ति वा? अस्तु, वदामः। छात्रः प्रश्नं चिन्तयति, छात्रेण प्रश्नः चिन्त्यते। अध्यापकः शिष्यं सूचयति, अध्यापकेन शिष्यः सूच्यते। बालः हस्तं क्षालयति, बालेन हस्तः क्षाल्यते। आरक्षकः चोरं गृह्णाति, आरक्षकेन चोरः गृह्यते। सा लेखनीं रक्षति, तया लेखनी रक्ष्यते। धीरः समस्यां विचारयति, धीरेण समस्या विचार्यते। बालः शिलां क्षिपति, बालेन शिला क्षिप्यते। सीता रोटिकां खादति, सीतया रोटिका खाद्यते। बालिका सखीं निन्दति, बालिकया सखी निन्द्यते। शिशुः चलनं न जानाति, शिशुना चलनं न ज्ञायते। धनिकः धनं ददाति, धनिकेन धनं दीयते। सुधा पुष्पं चिनोति, सुधया पुष्पं चीयते। लता वस्त्रं क्रीणाति। लतया वस्त्रं क्रीयते। समीचीनम्। एतेषु सर्वेषु कर्मपदम् एकवचनान्तम् आसीत्। इदानीं कर्मपदं यदि द्विवचनान्तं भवति तदा कर्मणि वाक्यं कथं भवति पश्यामः। अहं नेत्रे निमीलयामि, मया नेत्रे निमील्येते। अहं नेत्रे उन्मीलयामि, मया नेत्रे उन्मील्येते। पल्लवी हस्तमुपरि करोतु। पल्लवी कंकणे धरति, पल्लव्या कंकणे ध्रियेते। सः वृक्षौ पश्यति, तेन वृक्षौ दृश्येते। सा पत्रिके ददाति, तया पत्रिके दीयेते। एवं एतेषु सर्वेषु वाक्येषु कर्मपदं द्विवचनान्तम् अस्ति, तत्कारणतः क्रियापदमपि द्विवचनान्तम् एव अस्ति। एतादृशं वाक्यं भवान् वदतु। भवान् कर्तरि वाक्यं वदतु, सः कर्मणि परिवर्त्य वदति। वदतु। सः फले खादति, तेन
फले खाद्येते। सा श्लोकौ जानाति, तया श्लोकौ ज्ञायेते। शिष्यः अध्यापिके प्रणमति, शिष्येण अध्यापिके प्रणम्येते। कपिः पर्णे क्षिपति, कपिना पर्णे क्षिप्येते। उत्तमम्। एवम् एतेषु वाक्येषु सर्वत्र कर्मपदं द्विवचनान्तम् आसीत्, तत्कारणतः क्रियापदमपि द्विवचनान्तम् अस्ति। इतः परं कर्मपदं बहुवचनान्तं भवति, तदा क्रियापदमपि बहुवचनान्तमेव भवेत्। तादृशानि वाक्यानि इदानीं भवन्तः वदन्ति वा? अस्तु वदामः। भवती आरम्भं करोतु। सज्जनः अर्हान् पूजयति, सज्जनेन अर्हाः पूज्यन्ते। विज्ञानी संशोधनानि करोति, विज्ञानिना संशोधनानि क्रियन्ते। क्रीडकः धावनाङ्कान् प्राप्नोति, क्रीडकेन धावनाङ्काः प्राप्यन्ते। उत्तमम्। भवती वदतु। ते वृक्षान् आरोहन्ति, तैः वृक्षाः आरुह्यन्ते। सा प्राचीनवस्त्राणि क्षिपति, तया प्राचीनवस्त्राणि क्षिप्यन्ते। सा पुष्पाणि आनयति, तया पुष्पाणि आनीयन्ते। एकं नूतनं प्रयोगं कुर्मः। एवम् अत्र मया 6 शब्दाः लिखिताः सन्ति। इदानीं वयं कर्मणि वाक्यानि वदामः, तदा एतेषां शब्दानाम् उपयोगः कर्मपदरीत्या भवेत्। तादृशानि वाक्यानि वदन्ति वा? अस्तु वदामः। भवान् वदतु। अधिकारिणा सञ्चिके परिशील्येते। उत्तमम्। भवान् वदतु। मूर्खेण अपि विषयाः ज्ञायन्ते। उत्तमम्। भवती वदतु। आपणिकेन लेखन्यो दीयेते। उत्तमम्। दुष्टेन मार्गः नाश्यन्ते। मार्गाः। वदतु। दुष्टेन मार्गाः नाश्यन्ते। उत्तमम्। भवती वदतु। तया चालकाः पृच्छन्ते। उत्तमम्। तेन सचिवः अभिनन्द्यते। उत्तमम्। भवान् वदतु। पर्यवेक्षकेन चालकाः दण्ड्यन्ते। उत्तमम्। भवता एते विषयाः न स्पृश्यन्ते। छात्रेण लेखन्यौ क्रियेते। उत्तमम्। भवान् वदतु। पौरैः सचिवः दृश्यते। उत्तमम्। भवती वदतु। संशोधकेन विषयाः सङ्गृह्यन्ते। उत्तमम्। भवती वदतु। पथिकेन मार्गाः क्राम्यन्ते। इदानीम् अन्यविधम् एकम् अभ्यासं कुर्मः। अहम् एकं वाक्यं वदामि यत्र कर्मपदम् एकवचनान्तं भवति। तदा एकः गणः कर्मपदं द्विवचनान्तं कृत्वा वदति, अन्यः गणः कर्मपदं बहुवचनान्तं कृत्वा वदति। यथा बालकेन पाठः पठ्यते इति अहं वदामि, तदा एकः गणः बालकेन पाठौ पठ्येते इति, बालकेन पाठाः पठ्यन्ते। एवं रीत्या अभ्यासं कुर्मः। विद्यार्थिना पाठः पठ्यते। विद्यार्थिना पाठौ पठ्येते। विद्यार्थिना पाठाः पठ्यन्ते। तेन ग्रन्थः लिख्यते।
येन ग्रन्थौ लिख्येते तेन ग्रन्थाः लिख्यन्ते शिक्षकेन शिष्यः बोध्यते शिक्षकेन शिष्यौ बोध्येते उत्तमम् शिक्षकेन शिष्याः बोध्यन्ते मया लेखनी आनीयते मया लेखन्यौ आनीयेते मया लेखन्यः आनीयन्ते त्वया पत्रिका दीयते त्वया पत्रिके दीयेते त्वया पत्रिकाः दीयन्ते दुष्टेन बालिका ताड्यते दुष्टेन बालिके ताड्येते दुष्टेन बालिकाः ताड्यन्ते मर्कटेन फलं खाद्यते मर्कटेन फले खाद्येते मर्कटेन फलानि खाद्यन्ते लेखकेन काव्यं लिख्यते लेखकेन काव्ये लिख्येते लेखकेन काव्यानि लिख्यन्ते सेवकेन पात्रं क्षाल्यते सेवकेन पात्रे क्षाल्येते सेवकेन पात्राणि क्षाल्यन्ते। अब तक आपने जो अभ्यास देखा उनमें कर्मवाच का एकवचन, द्विवचन और बहुवचन में प्रयोग किया गया था। इदानीं कर्तरि वाक्यानि वदामि, भवन्तः तानि कर्मणि परिवर्त्य वदन्तु। वानराः शिलां क्षिपन्ति, वानरैः शिला क्षिप्यते, अनुजः वृत्तानि निवेदयति, अनुजेन वृत्तानि निवेद्यन्ते, कपिः शाखाः स्पृशति, कपिना शाखाः स्पृश्यन्ते, भक्ताः मुनिं नमन्ति, भक्तैः मुनिः नम्यते, धीरः समस्यां विचारयति, धीरेण समस्या विचार्यते। बहु समीचीनम्। अब तक आपने जो अभ्यास देखा उसमें कर्तृवाच्य प्रयोग से कर्मवाच्य प्रयोग में परिवर्तन था। इदानीम् अन्यम् एकं नूतनम् अभ्यासं कुर्मः। तत्र एका कथा अस्ति। सर्वाणि वाक्यानि कर्तरि सन्ति। भवन्तः कर्मणि वा भावे वा परिवर्त्य वदन्तु। एकः काकः अस्ति। प्रथमं वाक्यम् अहमेव वदामि। एकेन काकेन भूयते, सः तृषितः भवति, तेन तृषितेन भूयते, सः जलस्य अन्वेषणं करोति। वदन्तु। तेन जलस्य अन्वेषणं क्रियते, सर्वत्र पश्यति, सर्वत्र दृश्यते, कुत्रापि जलमेव न अस्ति। अहं वदामि, कुत्रापि जलेन एव न भूयते, सः सर्वत्र भ्रमति, तेन सर्वत्र भ्रम्यते, सुदूरं गच्छति, सुदूरं गम्यते, एकं घटं पश्यति, एकः घटः दृश्यते, जलं पातुं न शक्नोति, जलं पातुं न शक्यते, सः एकम् उपायं चिन्तयति, तेन एकः उपायः चिन्त्यते, शिलाखण्डान् आनयति, शिलाखण्डाः आनीयते, आनीयन्ते। पुनः वदन्तु। शिलाखण्डाः आनीयन्ते, घटे स्थापयति, घटे स्थाप्यते, जलम् उपरि आगच्छति, जलेन उपरि आगम्यते,
काकस्य आनन्दः भवति। काकस्य आनन्देन भूयते। सः सन्तोषेण जलं पिबति। तेन सन्तोषेण जलं पीयते। स्वनीडं गच्छति। स्वनीडं गम्यते। सुखेन जीवनं यापयति। सुखेन जीवनं याप्यते। बहु समीचीनं। भवन्तः इदानीं कर्मणि प्रयोगे निपुणाः जाताः। मैं समझती हूँ कि इतने अभ्यास देखने के बाद आपने कर्तरी और कर्मणि प्रयोगों के बारे में एक स्पष्ट चित्र प्राप्त किया होगा। वयम् इदानीम् एकं सुभाषितं शृणुमः। परोपकारः कर्तव्यः प्राणैरपि धनैरपि। परोपकारः कर्तव्यः प्राणैरपि धनैरपि। परोपकारजं पुण्यं न स्यात् क्रतुशतैरपि। परोपकारजं पुण्यं न स्यात् क्रतुशतैरपि। परोपकारः कर्तव्यः प्राणैरपि धनैरपि। परोपकारजं पुण्यं न स्यात् क्रतुशतैरपि। न स्यात् क्रतुशतैरपि। एतस्मिन् सुभाषिते परोपकारः वर्णितः अस्ति। अस्माभिः मनुष्यैः परोपकारः करणीयः एव। कदाचित् धनैः परोपकारः करणीयः, कदाचित् प्राणैः अपि परोपकारः करणीयः। किमर्थमित्युक्ते परोपकारकरणात् यत् पुण्यं लभ्यते तावत् पुण्यं शतं यज्ञान् कुर्मः चेदपि न लभ्यते। अतः अस्माभिः सदा परोपकाररतैः भवितव्यम्। हमें किसी प्रकार से परोपकार करना है, क्योंकि परोपकार करने से जो पुण्य मिलता है वो 100 यज्ञ करने से भी नहीं प्राप्त होता है। कहने का तात्पर्य ये है कि परोपकार सबसे अधिक पुण्यदायक है। अहम् इदानीम् एकां कथां वदामि। पूर्वं शिलादः नाम धर्मात्मा मुनिः आसीत्। सः पितॄणाम् आदेशेन मरणरहितस्य अयोनिजस्य पुत्रस्य प्राप्त्यर्थं तपः कृतवान्। इन्द्रः प्रत्यक्षः भूत्वा किम् आवश्यकम् इति पृष्टवान्। एषः शिलादः उक्तवान्, अयोनिजः पुत्रः आवश्यकः। परन्तु इन्द्रः स्वस्य असामर्थ्यम् अङ्गीकृतवान्। अनन्तरं शिलादः शिवस्य दर्शनार्थं घोरं तपः कृतवान्। शिवः प्रत्यक्षो भूत्वा भोः पुत्रक वरं वृणीष्व इत्युक्तवान्। तदा शिलादः स्वस्य आशां प्रकटितवान्। मम अयोनिजः पुत्रः आवश्यकः भवत्सदृशः इति। तदा शिवः उक्तवान्, पूर्वं ब्रह्मा मुनयः इन्द्रादयः मां प्रार्थितवन्तः अवतारं करोतु भूलोके इति। एतदनुसारम् अहं भूलोके अवतरिष्यामि। यद्यपि अहं जगतः पिता, तथापि भवतः पुत्ररूपेण अहं भवतः गृहे अवतरिष्यामि इति। कालः गतः। कदाचित् यज्ञक्षेत्रं कर्षन्ति स्म। तदा शिवस्य आदेशेन
एकः बालकः तत्रैव प्रत्यक्षः जातः। मुनयः ज्ञातवन्तः शिवस्य अनुग्रहेण एषः प्राप्तः अस्ति इति। अतः एतस्य नाम नन्दी इति कृतवन्तः। यदा नन्दिनः 5 वर्षाणि अतीतानि तदा वेदान्तादि शास्त्राणि सः अधीतवान्। कदाचित् मित्रावरुणौ तत्समीपे आगतवन्तौ। तौ उक्तवन्तौ, नन्दिन्, भवतः इतः परम् आयुष्यं केवलं 1.5 वर्षम् इति। एतत् श्रुत्वा नन्दिनः पिता शिलादः अत्यन्तं खिन्नः। सः प्रीत्या पुत्रस्य आलिङ्गनं कृत्वा रुदितवान्। तदा नन्दी वदति, भोः पितः, चिन्ता मास्तु, अहं शिवस्य विषये घोरं तपः करोमि, मृत्युं तर्पयामि, पुनः दीर्घम् आयुष्यं प्राप्स्यामि इति। सः वनं गच्छति, घोरं तपः करोति, पञ्चमुखं महादेवं सदाशिवं जपति। शिवः सन्तुष्टः भूत्वा उमया सह तिष्ठति। भोः, भवान् मत्समः एव अस्ति, भीतिः मास्तु। किमर्थं तव भीतिः? भवतः आयुष्यं दीर्घमस्ति, भवान् प्रपञ्चे यशस्वितया जीवनं करिष्यति इति वरं दत्तवान्। अनन्तरं नन्दी दीर्घकालं जीवितवान्। कथायाः अर्थः ज्ञातः खलु? आम्, ज्ञातः। धन्यवादः। नमो नमः। नमो नमः। इसी के साथ अब यह पाठ यही समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए